सौन्दर्यलहरी। शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुम्, न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयासं पांसुं तव चरणपङ्केरुहभवम् विरञ्ची सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्तेनं शौरिः कथमपि सहस्रेण शिरसाम् हरः संक्षुब्धैनं भजति भसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य तबकमकरन्दस्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां द्रष्टा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभित्यभिनया। भयात्त्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीम् पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पुष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरतः तथापेक्यः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। त्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना धनुर्बाणान् पाशं तृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमतितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिव्रते मणिद्वीपे नीपोप वनवति चिन्तामणिग्रहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम्। महीं मूलाधारे कमपि मणिपुरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सह रहसि पत्या विहरसे। सुधाधारा सारैश्च
रणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्या स्वां भूमिं भुजगनिभमध्युष्टवलयम् त्वमात्मानं कृत्वा त्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद् वसुदलकलाश्रत्रिवलय त्रिरेकाभिः सार्धम् तव शरणकोणाः परिणिताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरञ्ची प्रभतयः यदा लौकुस्तुक्याद् अमरललना यान्ति मनसा तपोभिर्दुष्पापामपि गिरिशसायुज्य पदवीम् नरं वर्षीयान्सं नयनविरसं नमर्सुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात् त्रुट्यत्काञ्चो विगलितदूकुला युवतयः शितौ षट्पञ्चाशद् द्विसमधिकपञ्चाशदुदके हुताशे द्वादिष्ट्यश्च चतुरधिकपञ्चाशदनिले दिवि द्विष्ट्रिंशन् मनसि च चतुष्षष्टिरिति ये मयूकेस्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरां सकृन्नात्वा नत्वा कथमिव सतां सन्निधदते मधुक्षीरद्राक्षा मधुरिमधुरीणाः भणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्ची प्रेयस्यास तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाञ्चां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चितयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनूच्छायाभिस्ते तरुणतरणी श्रीसरणिभिः दिवं सर्वामुर्वी मरुणिमणिमग्नानां स्मरति यः भवन्तस्यत्रस्य ध्वनहरिणशालीननयनाः सहोर्वशावशाः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदतो हरार्ध्वं ध्यायोऽध्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रविन्दुस्तनयुगाम् चिरन्तीमङ्गेभ्यः
किरणनिकुरम्भामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सपर्णां दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया तटिल्लेख्या तन्वीं तपनशशिवैश्वानरमयीम् निषण्णां शण्यामपुपरि कमलानां तव कलां महापद्माटव्यां मृदितमल मायेन मनसा महान्तः पश्यन्त्यो दधति परमाह्लाद लहरीम् भवानी त्वं दासे मयि वितरदृष्टिं स करुणामिति स्तोत्रं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुट मकुट निराजीत पदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोर् परमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यां मानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत्स वमपि वपुरि शस्तिरियति तदा पूर्वः सर्वं तदिदमनु गृह्णाति च शिव तवाज्ञामालम्ब्य क्षणचलित योर्भू लतिकयो त्रयाणां देवानां विगुणज नितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि तत्त्वा दोद्वा हनमणिपीठस्य निकटे तिता हेते शश्वन्म कुलित करोत्तम तमकुटाः विरञ्चीः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं किनाशो भजति धनधो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीली प्रदशा महासंसारेऽस्मिन् विहरति सति तत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्य कर्मण मशनाद्या हुतिविधिः प्रणाम स्तवेश सुख मखिलमात्मार्पणदृशा सपर्यापर्याय तव भवतु येन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभय जरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशत मखाद्या दिविशदः करालं यत्त्वे वलं कबलितवतः कालकलना न शम्भो सन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभविदः कठोरे कोटीरे कलसि जहि जम्भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनो योक्तिर्विजयते स्वदेहोद्भूताभिर्घृणिभिरणि माद्याभिरभितो निषेव्ये नित्ये त्वामहमिति तदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं प्रणयतो महासंवर्ताग्निर्विरचयति
निराजनविधिं चतुष्षष्ट्या तन्त्रैः सकलमति सन्धाय भुवनम् स्थितस्तसिद्धि प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वर्निर्बन्धा दखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीत रदिदम् शिवः शक्ति कामः क्षितिरतरविः शीतकिरणः स्मरोहंसः शक्रस्तदनो च परामारहरयः अमीरुल्लेखाभिस्ति त्रिभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोर् निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवग्नौ ज्वहन्तः सुरभिघृत धाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानं मनघम् अतः शेषित्यय मुभय साधारणतया स्थितः सम्बन्धो वा समरस परानन्दपरयोः मनस्त्वं व्योम त्वं मरुदसि मरुस्ता रतिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभ्रशे तवाज्ञा चक्रस्थं तपनशशि कोटि द्वितिधरम् परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशि शुचीनाम विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययो कान्त्यायन्त्याः शशिकिरणसारूप्यसरणे विधुतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मिलितसंवित् कमलमकरन्दैकरसिकम् भजे हंसद्वन्द्वं किमपि महतां मानसचरम् यदा लापादृष्ट्या दशगुणितविद्या परिणतिर् यदा दात्ते तोषाद् गुणमखिल मद्भय पय इव तव स्वादिष्टाने हुतवः मदिष्टाय निरतं तमीडे संवर्तं जननि महतिं तां च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्रार्या दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थिपुरणया पुरन्नाना रत्नाभरणपरिणधेन्द्रधनुषं तव श्यामं मेघं तमपि मणिपूरैकशरणम् निषेवे वर्षत्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहत्समयया लास्यपरया नवात्मानं मन्ये नवरस महाताण्डवनटम् उभाभ्यामेताभ्या मुदयविधि मुद्दिश्य दयाया सनाताभ्यां जज्ञे जनकजननी मज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितम् किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः स नीडे यच्छा यच्छूर्रणशबलं चन्द्रशकलं धनुः शौनासीरं किमति न निबध्नाति
दिशणाम् धुनोतु ध्वान्तम् नस्तुलित दलितेन्दिवरवनम् घनस्निग्धश्लक्ष्णम् चिकुरनिकुरुम्बम् तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये वलमथनवाटी विटपिनाम् तनोतु क्षेमं नस्तव वदनसौन्दर्यलहरी परिवाहा स्तोत्रः तरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिर द्विष्वां बृन्दैर्बृन्दी कृतमिव नवीर्नाक किरणम् अरालैः स्वाभाव्या दलिकलभ सश्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरु अरुचिम् दरस्मेरे यस्मिन् दशनरुचि किञ्जल्क रुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलिह ललाटं लावण्य द्वितिविमल माभाति तव य द्वितीयं तन्मन्ये मुकुटघटितं चन्द्रशकलम् विपर्यासान्यासा दुभयमपि सम्भूय च मितः सुधालेपस्तुतिः परिणिमति राकाहि मकरः भ्रुवौ भुग्ने किञ्चिद् भुवनभय भङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकर रुचिभ्यां धृतगुणम् धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तर मुमे अहः सूते सव्यं तव नयन मर्कात्मक तया त्रिया मां वामं ते सृजति रजनी नायकतया तृतीया ते दरदलित हेमाम्बु जरुचिः समाधत्ते सन्ध्यां दिवसनिशा योरन्तरचरीम् विशाला कल्याणी स्फुटरुचिर योध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नामव्य वहरण योग्या विजयते कवीनां सन्दर्भ तबक मकरन्दैक रसिकम् कटाक्ष व्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुच्यन्तौ द्रष्टौ तव नवरसा स्वादतरला वसूया संसर्गा दलिकनयनम् किञ्चिदरुणम् शिवे चर्रुङ्गाराद्र तदितरजने कुस्तनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराह्युभ्यो भीता तरसिरुह सौभाग्यजननी सखीषु स्मेरा ते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि ददति पुराम्भेतुश्चित्त प्रशमरस विद्रावणफले इमे नेत्रे गोत्रा धरपति कुलोत्तंस कलिके तवाकर्णाकृष्ट स्मरशर विलासं कलयतः विभक्त्रत्रैवर्ण्यं व्यतिकरित लीलाञ्जनतया विभाति त्वन्ने त्रत्री तयमिद मीशानदयिते पुनः सृष्टुं देवान् द्रुहिण हरिरुद्रानुपरतान् रजः सत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तृं नः पशुपतिपराधीन
हृदये दयामित्रैर्नेत्रैर्रुणधवलश्यामरुचिभिः नदः शोणो गङ्गा तपनतन येति ध्रुवममुम् त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये त्वदुन्मेषाजातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयन पैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाः शफरिकाः इयं च श्रीर्बद्धच्च दपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्राघी यस्या दरदलित नीलोत्पल रुचा दवीयांसं दीनं स्नपय कृपया वामपि शिवे अनेनायं धन्यो भवति न च ते हानिरियता वने वा हार्मे वा तमःकर निपातो हिमकरः अरालं ते पाली युगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् पाङ्गव्यासाङ्गो दिशति शरसन्धानधिषणाम् पुरद्गण्डाभोग प्रतिफलित ताटङ्कयुगलम् चतुश्चक्रम् मन्ये तव मुखमिदं मन्मथ रथम् यमारुह्य द्रुह्य तव निरतमर्केन्दुचरणम् महावीरो मारः प्रथमपतये सज्जितवते सरस्वत्याः सूक्तिर्मृतलहरिकौशल हरिः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्काराश्लाघा चलित शिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंश तुहिनगिरि वंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहन्नन्तर्मुक्ताः शिशिरतर निःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि च मुक्तामणिधरः प्रकृत्या रक्तायास्तव स्तुदति दन्तच्छदरुचेः प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलन रागादरुणितम् तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबताम् चकोराणामसि दतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरी मम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भ्रंशं काञ्जिकधिया अविश्रान्तं पत्युर्गुणगण कथाम्रेण न जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायः स्फटिकदृशदच्छच्छ विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान् पहृत शिरस्त्रैः कवचिभिर्निवृत्तश्चाण्डांश
त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशद कर्पूरशकला विलीयन्ते मातस्तव वदनताम्बूलकबलाः विपञ्चा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुरैर्पलपिततन्त्रिकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्रष्टं तुहिनगिरिणा वत्सलतया गिरेशोनो दत्सं मुहुरधर पानाकुलतया करग्राह्यं शम्भोर्मुखमुकुर व्रन्तं गिरिसुते कथं कारं भ्रूमस्तव चिबुकमौपम्य रहितम् भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनाल श्रियमियम् स्वतः श्वेता काला गुरु बहुल जम्बाल मलिना मृणालीलाक्लित्यं वहति यदधो हारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नाना विधमधुररागाकर भुवाम् त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतस्रणां चतुर्भिः सौन्दर्यं सरसिजभवः स्तौतिवदनैः नखेभ्यः सन्त्रस्सन् प्रथममथना दन्धकरिपो चतुर्णां शीर्षाणां सममभय हस्तार्पण धिया नखानामुद्योतैर्नवनलिन रागं विहसताम् कराणां ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलम् यदि क्रीडल्लक्ष्मी चरणतल लाक्षरस क्षणम् समं देवी स्कन्दद्वीप वदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुत मुखं यदा लोक्या शङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झडति अमु ते वक्षोजावमृतरस माणिक्य कुतुपौ न सन्देहस्पन्दो नगपति पताके मनसि नः पिबन्तौ तौ यस्मादविदित वधूसङ्ग रसिकौ कुमारावद्यापि द्विरद वदन क्रौञ्चदलनौ वहन्त्यम्बा स्तम्भेरमदनुज कुम्भ प्रकृतिभिः समाराब्धां मुक्तामणिभिरमलां हारलतिकां कुचाभोगो बिम्बाधर रुचिभिरन्तः शबलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशु रास्वाद्य तव यत् कवीनां प्रौढानामजनि कमनीयः कवयिता हरक्रोध ज्वाला वलिभिरवलीढेन वपुषा गभीरेते नाभि सरसि कृतसङ्गो मनसिजः समुत्तत्स्थौ तस्मात्
दचलतनये धूमलतिका जनस्तां जानीते तव जननी रोमावलीरिति यदेतत् कालिन्दीत नुतर तरङ्गाकृतिशिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधियाम् विमर्दादन्योनं कुचकलश योरन्तरगतं तनूभूतं व्योम प्रविशदिव नाभिं कुहरिणीं स्थिरो गङ्गावर्तः स्तनमुकुल रोमावली लता कलावालं कुण्डं कुसुमशरतेजो हुतभुजः रतिर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनय नानां विजयते निसर्ग क्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूतेर्नारीति लक शनैकैस्तृट त्य इव चिरं ते मध्यस्य त्रुटित तटिनीति रतरुणा समावस्तास्थेम्नो भवतु कुशलं शैलतनये कुचौ सद्यः स्विद्यत् टघटित कूर्पास भीदुरौ कशन्तौ दोमूर्ले कनकल शाभौ कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिधा नद्धं देवी त्रिवलि लवलि वल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजा नितम्बा दाचिद्य त्वयि हरणरूपेण निधदे अतस्ते विस्तीर्णो गुरुरय मशेषां वसुमतीं नितम्ब प्राग्भारः स्थगयति लघुत्वं नयति च करिद्राणां शुण्डान् कनककदली काण्डपटली मुवाभ्या मुरुभ्या मुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिग्ने जानुभ्यां विबुधकरि कुम्भ द्वयमसि पराजेतुं रुद्रं द्विगुणशर गर्भौ गिरिसुते निषङ्गौ जङ्घे ते विषम विशीखो भाडमकृत यदग्रे दृश्यन्ते दशशर फलाः पादयुगली नखाग्रच्छाद्मानः सुरमुकुट शाणैकनिशिता श्रुतीनां मूर्धानो दधति तव यौ शेखरतया ममापेत्यौ मातः शिरसि दयाया देहि चरणौ ययोः पाद्यं पातः पशुपति जटाजूटतटिनी ययोर्लाक्षा लक्ष्मीर्ऋणहरि चूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयो स्तवास्मै द्वन्द्वाय स्फुटरुचिर सालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवन कङ्केलितरवे मृषा कृत्वा गोत्र कलनमथ वैलक्षनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तः शल्यं दहनकृत मन्मूलितवता तुलाकोटिक्वाणैः किलिकिलि तमीशान रिपुणा हिमानि हन्तव्यं हिमगिरि निवासैकचतुरौ निशायां निद्राणां निशि चरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमति
सृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयश्चित्रमिह किम्। पदं ते कीर्तीनां प्रपदमपदम् देवि विपदां कथं नीतं सद्भिः कठिनकमठी कर्पूरतुलां कथं वा बाहुभ्यामुपयमन काले पुरभिदा यदा दाय न्यस्तं द्रशदि दयमानेन मनसा नखैर्नाकस्त्रीणां करकमल संकोच शशिभिः स्तरूणां दिव्यानां हसत इव ते चण्डी चरणौ फलानि स्वस्तेभ्यः किसलय कराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमणि शमहाइन ददतौ ददाने दीनेभ्यः श्रियमणि शमाशानु सदृशी ममन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तबक सुभगे यातु चरणे निमज्जन्म जीव करणचरणः षट्चरणताम् पदन्यास क्रीडा परिचय मिवारब्धु मनसः कलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणि मञ्जीर रणित छलादाच्च क्षाणां चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरि रुद्रेश्वर भृतः शिवः स्वच्छाच्छाया घटितकपट प्रच्छदपटः त्वदीयानां भासां प्रतिफल नरागारुणतया शरीरी शर्रुङ्गारो रस इव दृशां दोग्धि कुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभा चित्ते दृशदुपल शोभा कुचतटे वृषं तन्वी मध्ये प्रथुरु रसिजारोह विषये जगत्त्रातुं शम्भोर् जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनीकर बिम्बं जलमयं कलाभिः कर्पूरैर्मरकत करण्डं निबिडितम् अगस्त्वद् भोगेन प्रतिदिनमिदं रिक्त कुहरं विधिर्भूयो भूयो निबडयति नूनं तव कृते पुरा रातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणा नाम सुलभा तथा हेते नीताः शतमखमुखाः सिद्धिमतुलां तव द्वारोपान्त स्थितिभिरणि माद्या भिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धन्यैः महादेवं हित्वा तव सति सती नामचरमे कुचाभ्यामासङ्गः कुरव कतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणग्रहणीमा गमविदो हरेः पत्नीं पद्मां हर सहचरी मद्रीतनयां तुरीया कापि त्वं दुरधिगम निस्सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले मातः कथय कलितालप्त करसं पिबेयं विद्यार्थी तव चरण निर्णे जनजलम्
प्रकृत्या मूकानामपि च कविता कारणतया कदा धत्ते वाणी मुखकमल ताम्बूलरसताम्। सरस्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं तद्भजनवान्। प्रदीपज्वालाभिर्दिवसकर निराजनविधिः सुधासूतेश्चन्द्रोपलजलल वैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधि सौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिर्यम्। सौन्दर्यलहरी मुख्यस्तोत्रं सौवार्तदायकम् भगवत्पाद संक्लुप्तं पठेन् मुक्तो भवेन्नरः। इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्द भगवत्पूज्य पादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ सौन्दर्यलहरी सम्पूर्णा